सरदारः वल्लभ भाई पटेलः पञ्चसप्तत्यधिक अष्टादशशततमे वर्षे अक्टोबर मासस्य एकत्रिंशत्तमे दिनांके गुजरात प्रदेशस्य खेड़ा नगरे जातः अयम् भारतस्य प्रथमः गृहमंत्री प्रथमः उपप्रधानमंत्री प्रसिद्धः स्वतंत्रता संग्राम सेनानी अभिभाषकः राजनीतिज्ञः च आसीत्। निर्धनतायाः कारणात् तस्य बाल्यकालः अभावग्रस्तः आसीत्। सः अभिभाषकः भवितुम् इच्छति स्म, अतः सः कथमपि धनस्य व्यवस्थां कृत्वा लंडन नगरात् अभिभाषकस्य शिक्षां प्राप्तवान्। लंडनतः आगत्य सः अहमदाबाद नगरे अभिभाषकस्य कार्यम् आरब्धवान्। सः अहमदाबाद नगरस्य प्रसिद्धेषु अभिभाषकेषु एकः अभवत्। सः कालांतरे गांधीवर्यतः प्रभावितः जातः। यदा गांधीवर्यः कृषकाणां कृते नीलक्रान्तिम् आरब्धवान्, तदा वल्लभभाई पटेलः अपि तस्मै समर्थनं दत्तवान्। एकदा खेड़ाक्षेत्रे अल्पवृष्टेः कारणात् अन्नोत्पादनं न अभवत्। तदा वल्लभभाई पटेलः सर्वैः कृषकैः सह आन्दोलनं कृत्वा आङ्ग्लसर्वकारतः करे अनुदानं प्राप्तवान्। अनन्तरं सः कृषकाणां कृते बारडौली आन्दोलनं कृत्वा तेषाम् अधिकाराणां रक्षणं कृतवान्। एतस्मात् कारणात् गांधीवर्यः पटेलतः अत्यधिकः प्रभावितः जातः, तथा च तस्मै सरदारः इत्यस्य उपाधिं दत्तवान्। तदा आरभ्य सः सरदार वल्लभभाई पटेलः नाम्ना प्रसिद्धः जातः। जलियावाला बाग नरसंहारस्य अनन्तरं गांधीवर्यः असहयोग आन्दोलनं कृतवान्। तदा सरदारः पटेलः अपि स्वसमर्थनं दत्तवान्, तथा च स्व आङ्ग्लवस्त्राणां बहिष्कारं कृतवान्। सः 20-21 शततमे वर्षे गुजरात प्रदेशस्य कांग्रेसस्य अध्यक्षः चयनितः जातः। सः 22-21 शततमे वर्षे 24-21 शततमे वर्षे तथा च 27-21 शततमे वर्षे अपि गुजरात कांग्रेसस्य अध्यक्षरूपेण चयनितः जातः। कालांतरे भारतदेशे स्वतंत्रतायाः कृते गतिविधयः तीव्राः जाताः। सः अपि बहुवारं कारावासं प्रति गतवान्। फलस्वरूपं 27-21 शततमे वर्षे भारतं स्वतंत्रं जातम्। सः भारतस्य प्रथमः गृहमंत्री तथा च प्रथमः उपप्रधानमंत्री अभवत्। किन्तु इदानीम् अपि 260-500 प्रदेशानाम् उपरि आङ्ग्लानाम् अधिकारः न आसीत्। एतस्मात् कारणात् ते भारतस्य भागाः अपि न अभवन्। सरदारः वल्लभभाई पटेलः तान् सर्वान् प्रदेशान् भारतदेशे विलयान् कारितवान्, किन्तु अस्मिन् कार्ये अपि सः विघ्नानि प्राप्तवान्। जूनागढ़ क्षेत्रस्य नवाबः पाकदेशे विलयं कर्तुम् इच्छति स्म, किन्तु तत्रत्याः जनाः भारतदेशे विलयं कर्तुम् इच्छन्ति स्म। तदा तत्रत्याः जनाः पटेलस्य सहयोगं कृतवन्तः, तथा च तत्रत्याः नवाबः स्वप्राणान् रक्षयितुं पाकदेशं प्रति पलायनं कृतवान्। हैदराबाद नगरस्य नवाबः अपि भारतदेशे विलयं न इच्छति स्म, किन्तु पटेलः तत्र सेनां प्रेषयित्वा हैदराबादं भारते विलयं कारितवान्। अस्मिन् कार्ये रक्तस्य एकः अपि बिन्दुः न प्रवाहितः जातः। एतस्मात् कारणात् सः लौहपुरुषः इति नाम्ना प्रसिद्धः जातः। 50-21 शततमे वर्षे हृदयाघातेन सः दिवंगतः जातः। 91-21 शततमे वर्षे भारतसर्वकारः तस्मै भारतरत्नेन सम्मानितवान्। तस्य जन्मदिवसः भारतदेशे राष्ट्रिय एकतादिवसः रूपेण आयोज्यन्ते। 18-2000 तमे वर्षे गुजरात प्रदेशे बड़ौदा नगरस्य समीपे तस्य
विश्वस्य सर्वतमा उन्नततमा प्रतिमा प्रधानमंत्री मोदी महोदयेन अनावृता जाता। सः अद्यापि विश्वस्य कृते आदर्शः अस्ति। सरदारः वल्लभभाई पटेलः 5